नमो नमः। स्वकीयं व्याख्यानमिदानीम् आरभे। तर्हि ह्यः मया प्रत्यक्षस्य प्राचीनन्याये कीदृशं स्वरूपम् इति प्रतिपादितमासीत्। तत्रापि मया एतद् स्पष्टीकृतमासीत् यत् प्राचीनन्याय इति पदेन मया अत्र किं स्वीकृतमस्ति, किं मनसि निधाय अस्य पदस्य प्रयोगः मया कृतः। यतो हि परंपरया अस्य पदस्य प्रयोगः भिन्ने अर्थे भवति। अत्र तु मया कस्मिंश्चित् अन्ये अर्थे अस्य पदस्य प्रयोगः विहितः। तथा च मया प्रतिपादितमासीत् यत् तत्त्वचिन्तामणि ग्रन्थस्य प्रतिपादितमासीत् यत् तत्त्वचिन्तामणि ग्रन्थस्य प्रणेता यः गङ्गेशोपाध्यायः सः नव्यन्यायस्य प्रणेता स्वीक्रियते। प्रायशः गङ्गेशात् प्राक्तनाः ये नैयायिकाः ते प्राचीननैयायिकपदेन बोध्याः भवन्ति, परन्तु मया स्वस्मिन् व्याख्याने ह्यः एतत् प्रतिपादितं यत् वाचस्पतिमिश्रात् प्राक्तना प्रत्यक्षस्य या व्याख्या, प्रत्यक्षसूत्रस्य या व्याख्या विद्यते, सा व्याख्या काचित् अन्या व्याख्या भवति। सा एव व्याख्या मया अत्र प्रत्यक्षस्य प्राचीनन्याये स्वरूपम् इति धिया स्वीकृतम्। अतएव नव्यन्याये कीदृशं स्वरूपं स्वीक्रियते प्रत्यक्षस्य इति इदानीं व्याख्यातुं ममायं प्रयासः। तथा हि नव्यन्याये गङ्गेशात् अनन्तरं गङ्गेशम् आरभ्य वा यथा स्वरूपं स्वीक्रियते प्रत्यक्षस्य तस्य विषये या चर्चा क्रियते, तत्र वाचस्पतिमिश्रस्य उल्लेखं विना चर्चा पूर्णा न भवति। यतो हि यथा प्रत्यक्षस्य स्वरूपं नव्यनैयायिकैः व्याख्यायते तस्य बीजं वाचस्पतिमिश्रेणैव प्रदर्शितम्। वाचस्पतिमिश्रेणैव तावत् इदं प्रथमतया निर्विकल्पक सविकल्पक भेदेन प्रत्यक्षस्य द्वौ भेदौ उपदर्शितौ। यतो हि वाचस्पतिमिश्रात् प्राक् वाचस्पतिमिश्रस्य गुरुः त्रिलोचनः एतादृशं भेदं व्याख्यातवान्, परन्तु तस्य ग्रन्थः न्यायमञ्जरी इदानीं नैव उपलभ्यते। तथा च किम् एतत् प्रतिपादितम् अनया रीत्या वाचस्पतिमिश्रेण यदा हलो कश्चन विघ्नः अस्ति वा? अस्तु, तर्हि तत्र काचित् समस्या तत्र जागर्ति। यतो हि प्रत्यक्षस्य यादृशं स्वरूपं प्राचीनन्याये परिष्कृतं प्रतिपादितमासीत्, तत्र एषा समस्या जागर्ति यत् यदि प्रत्यक्षं सर्वथा व्यवसायात्मकं भवति, सर्वथा अव्यपदेश्यं भवति, तर्हि भ्रमस्य कः अवसरः? कथं कदाचिदपि किंचित् ज्ञानं भ्रमात्मकं भवितुमर्हति इति एषा तत्र महती समस्या विद्यते। यतो हि यदि सर्वथैव सविकल्पकमेव, सविकल्पकं नाम व्यवसायात्मकम् इति पदे इदानीं वच्मि, यदि सर्वथापि ज्ञानं व्यवसायात्मकमेव, तर्हि कुत्रचित् स्थले भ्रमात्मकं ज्ञानं कुतः जायते, कुत्रचित् स्थले प्रमात्मकं ज्ञानं कुतो जायते, अस्य विषये व्याख्यानं कर्तुं नैव शक्यते। परन्तु यथा प्रतिपादितं वाचस्पतिमिश्रेण तया रीत्या अस्यापि व्याख्यानं कर्तुं शक्यम्।
वाचस्पति मिश्रेण तावत् प्रत्यक्षस्य द्वौ भेदौ उपदर्शितौ। एकः भेदः भवति निर्विकल्पकं सविकल्पकं, तथा च निर्विकल्पकं प्रत्यक्षम् एकं, सविकल्पकं प्रत्यक्षम् अपरम्। निर्विकल्पकं नाम तत्र उच्यते निष्प्रकारकं ज्ञानं निर्विकल्पकम्। नव्यनैयायिकाः यथा एतत् परिष्कुर्वन्ति, प्राचीन न्याये किं वा वाचस्पति मिश्रेण न तथा तत्र तथा परिष्कारः तथा स्वरूप निर्वचनं प्रतिभाति। परन्तु वाचस्पति मिश्रेणापि तावत् संकेतस्तु उपदर्शित एव। संकेतस्तु अनया रीत्या उपदर्शितः यत् यत्र प्रत्यक्षस्य या प्रक्रिया विद्यते तस्यां प्रक्रियायां सः इदं प्रथमतया प्रतिपादयति प्रत्यक्षम् एतद् द्विविधम्, एकं निर्विकल्पकम् अपरं सविकल्पकम्। निर्विकल्पकं तावत् अनन्तरम् एवं परिष्क्रियते यत् निष्प्रकारकम्। तथा च नव्यनैयायिकैः कथं निर्विकल्पक सविकल्पकयोः भेदः प्रतिपादितः, भेदः स्वीकृतः गन्तव्यम्। वाचस्पति मिश्रेण यः मार्गः आविष्कृतः आसीत् इन्द्रियार्थ सन्निकर्ष उत्पन्नं ज्ञानं प्रत्यक्षम् इति प्रत्यक्षस्य लक्षणं, तत्तु नव्यनैयायिकैः सर्वैरपि एकवाक्यतया एकमनसा स्वीकृतम्। सर्वैरपि एवमेव स्वीक्रियते यत् प्रत्यक्षं प्रत्यक्षस्य इदमेव लक्षणम्, इदं पर्याप्तं। तत्र काचन समस्या उद्घाट्यते। का समस्या तत्र उद्घाट्यते? तत्र एवं प्रश्नः समुदेति यत् इदं प्रत्यक्ष लक्षणम् ईश्वर प्रत्यक्षे संगतं न भवति। कुतस्तावत् ईश्वरस्यापि प्रत्यक्षं जायते, ईश्वरस्यापि यज्ज्ञानमस्ति तज्ज्ञानं प्रत्यक्षात्मकमेव। तस्मिन् प्रत्यक्षात्मके ईश्वरीय ज्ञाने अस्य लक्षणस्य अव्याप्तिः कुतः? जन्यत्वस्यैव अभावात्। ईश्वरीयं ज्ञानं सर्वथा नित्यं भवति, जन्यं न भवति। जन्यत्वाभावात् इन्द्रियार्थ सन्निकर्षजन्यत्वमपि तस्मिन् ज्ञाने नैव आगमिष्यति इति हेतोः। इन्द्रियार्थ सन्निकर्षजन्यं ज्ञानं प्रत्यक्षम् इति प्रत्यक्षलक्षणं तत्र न समन्वयति इति अस्य लक्षणस्य अव्याप्तिः। इमाम् अव्याप्तिं परिहरितुम् एकः मार्गः आविष्कृतः भवति। नव्यनैयायिकैः उच्यते यत् ज्ञानाकरणकं ज्ञानं प्रत्यक्षम्। प्रत्यक्षमित्युच्यते यज्ज्ञानं प्रति ज्ञानं करणं न भवति। तत्र इदम् अवगन्तव्यं, ज्ञानस्य यज्ज्ञानं प्रति करणता न भवति। अत्रैतत् नोच्यते यत् ज्ञानस्य यज्ज्ञानं प्रति कारणता न भवति इति नोच्यते। यतो हि प्रत्यक्षं प्रति इन्द्रियार्थ सन्निकर्षस्य कारणत्वे स्वीकृते अपि तस्य प्रत्यक्षं प्रति कारणता तु भवति। अनेकत्र सविकल्पक प्रत्यक्षं यत्र जायते तत्र ज्ञानस्य प्रत्यक्षं प्रति कारणत्वं स्वीक्रियते। तस्तावत् यतो हि तत्र इदं कारणं यत् सविकल्पक प्रत्यक्षं यद् भवति, सविकल्पकं ज्ञानं यद्भवति तज्ज्ञानं वस्तुतः विशेषण ज्ञानजन्यं भवति। कमाद्भेदोः? यतो हि सविकल्पकं प्रत्यक्षं वस्तुतः विशिष्ट बुद्धिः, याष्ट बुद्धिर्भवति सा सर्वा अपि विशेषण ज्ञानजन्य इति स्वीकृतः सिद्धान्तः। नैयायिकैरपि स्वीक्रियते, प्राभाकरैरपि स्वीक्रियते एष सिद्धान्तः। तथा हि सर्वापि विशिष्ट बुद्धिः विशेषण ज्ञानजन्य, तर्हि सविकल्पक प्रत्यक्षमपि विशेषण ज्ञानजन्यम्। तर्हि विशेषण ज्ञानजन्यत्वात् अस्य ज्ञानस्य ज्ञान कारणकत्वं विद्यते। अतः प्रत्यक्षात्मकं सविकल्पस्य कारणत्वं विद्यते।
अतएव नैतद् वक्तुं शक्यं यत् यज्ञानं प्रति ज्ञानं कारणं न भवति तज्ज्ञानं प्रत्यक्षम्। अतएव नैयायिकाः वदन्ति यत् यज्ञानं प्रति ज्ञानं करणं न भवति। ज्ञानस्य कर्ता स्यात्, कारणता भवति तत्क्षतिः। करण कारणयोर्मध्ये किमन्तरम्? यद् विशिष्टं कारणं भवति, विशिष्टं कारणं नाम व्यापारात् साधारणं कारणं यद् भवति तद् भवति करणम्। तथा ही प्रत्यक्षं प्रति कदाचित् किमपि ज्ञानं करणं न भवितुमर्हति। करणं भवितुमर्हति नाम असाधारणं कारणं न भवितुमर्हति। असाधारण कारणत्वाभावात्, व्यापारवत् असाधारण कारणत्वाभावात् कदाचिदपि किमपि ज्ञानं सविकल्पक प्रत्यक्षं प्रति करणं न भवति। कारणं तु भवति, कारणत्वे न विवादः। कारणत्वं तु स्वीकर्तुं शक्यं, कारणत्व स्वीकार कारणत्वं तु नैयायिकैः स्वीक्रियते एव। यतोहि तत्रैव एषः विवादः। तत्र प्रथमस्तावत् विवादः नैयायिकस्य बौद्धेन सह विद्यते। बौद्धाः तावत् ब्रुवते यत् निर्विकल्पकं यद् भवति तदेव प्रत्यक्षं विद्यते, सविकल्पकं यद् भवति तत् प्रत्यक्षं नास्ति। कुतः प्रत्यक्षं नास्ति? तत्र बौद्धैः एवं प्रोच्यते यत् कथं कारणं सविकल्पकं प्रत्यक्षं भवितुमर्हति। यतोहि तत्तु इंद्रिय व्यापारानन्तरमेव न जायते, किन्तु इंद्रिय व्यापारानन्तरं कदाचित् स्मरणादिना व्यवधानात् निर्विकल्पकानन्तरं सविकल्पकं जायते। तथा च एवं नास्ति यत् प्रथमं निर्विकल्पकं भवति तदनन्तरं त्वरितमेव सविकल्पकं भवति, किन्तु निर्विकल्पकानन्तरं कदाचित् स्मरणादि व्यापारोऽपि भवति, तदनन्तरं सविकल्पकं जन्यते। यदि निर्विकल्पकानन्तरं स्मरणादि व्यापारद्वारा सविकल्पकं जन्यते तर्हि सविकल्पकस्य इन्द्रियजन्यत्वमेव न भवितुमर्हति। सत्यैवम् इन्द्रियार्थसन्निकर्षोत्पन्नत्वमेव तत्र नास्ति। कुतः? सविकल्पकस्य प्रत्यक्षस्य प्रत्यक्षत्वं निर्वहेत् इति समस्या उद्घाट्यते बौद्धैः। नैयायिकास्तावद् एवं ब्रुवते यत् यद्यपि नाम स्मरणद्वारा तत्र व्यवधानं भवति, परन्तु तत् सविकल्पक ज्ञानं सर्वथापि इंद्रिय निरपेक्षमेव भवति इति न उच्यते। अतएव सविकल्पकस्यापि प्रत्यक्षत्वमेव स्वीकर्तव्यम्। अस्मिन् विषये महान् वादविवादः प्रचलति नैयायिक बौद्धयोः। वाचस्पतिमिश्रेण तावत् भरतकीर्तेः महत् खण्डनं विहितं, सुदीर्घं खण्डनं विहितं तात्पर्यटीकां, यत्र सः समुपस्थापयति यत् सविकल्पक प्रत्यक्षस्य प्रामाण्यं कुतः स्वीकर्तव्यम्। तर्हि सविकल्पकं यदि ज्ञानजन्यं भवति, ज्ञानजन्यत्वे सत्यपि तस्य यदि नाम निर्विकल्पक समनन्तरमेव सविकल्पकं स्वीक्रियते, तदानीमपि सर्वथा तु एवं नास्ति यत् निर्विकल्पक समनन्तरमेव प्रत्यक्षं भवति सविकल्पकम्। कदाचित् तु निर्विकल्पकानन्तरं स्मरणं भवति, स्मरणानन्तरं प्रत्यक्षं भवति। यतोहि प्रत्यक्षकाले शब्दस्यापि स्मरणं भवति, तर्हि शब्दोऽपि प्रतिभासते। तर्हि शब्दस्य यत् प्रतिभानं भवति तत् प्रतिभानं कदाचिदपि इन्द्रियेण द्वारा न भवितुमर्हति, अपि तु तत्तु स्मरणं शब्दस्य कदाचित् स्मरणादिना उद्बोधकवशादेव भवितुमर्हति। तथा च एतत् स्वीकर्तव्यं यत् विकल्पक प्रत्यक्षं यद् उच्यते तत्
वस्तुतः सर्वथैव इन्द्रियजन्यं न भवति साक्षात्। अतएव इन्द्रियजन्यत्वाभावात् तस्य प्रत्यक्षत्वमेव न स्वीकर्तुं युक्तम् इति बौद्धाः वदन्ति। नैयायिकाः तावत् नैतत् स्वीकुर्वन्ति। तेषां मते वस्तुतः अस्माकं व्यवहारः भवति। घटमहं जानामि इति सर्वस्यापि अनुव्यवसायो जायते। तर्हि घटमहं जानामि इति यदि सर्वस्य अनुव्यवसायः जायते तर्हि स अनुव्यवसायः प्रामाणिकः न भवितुमर्हति यदि घटस्य चक्षुषा प्रत्यक्षं न जायेत। एतदर्थं सविकल्पक प्रत्यक्षस्यापि इन्द्रियजन्यत्वमेव स्वीकर्तुं युक्तम् इति नैयायिकाः। कुतः? यतोहि तत्र इदं कारणं यत् घटमहं पश्यामि, घटमहं जानामि, घटमहं पश्यामि इति यद् ज्ञानं भवति, तर्हि यदि बौद्धरीत्या एतत् स्वीक्रियते यत् चक्षुषा केवलं संवेदनात्मकमेव ज्ञानं भवति, तर्हि तत्र घटमहं जानामि इति अनुव्यवसायः न भवितुमर्हति। यतोहि ततः प्राक् व्यवसायोऽपि न जातः। यतोहि इदं पश्यतु, एकं ज्ञानम् आलोचनात्मकम्, अपरं ज्ञानं व्यवसायात्मकं, तृतीयं ज्ञानम् अनुव्यवसायात्मकम् इत्येषः क्रमः न्यायदिशा। एषः क्रमः वस्तुतः प्रशस्तपादे अपि प्रतिपादितः। प्रशस्तपादः वदति प्रथमम् आलोचनात्मकम्, आलोचनात्मकं ज्ञानम् इति प्रशस्तपादस्य शब्दः विद्यते, आलोचनम् इति। पुनश्च अपरं ज्ञानं भवति व्यवसायात्मकं, व्यवसायानन्तरं तु अनुव्यवसायः भवति। तर्हि व्यवसायानन्तरम् अनुव्यवसायः जायते इति यः क्रमः, तत्रापि यत्र यद् आलोचनमस्ति, यः व्यवसायः विद्यते, द्वयोर्मध्येपि कदाचित् स्मरणादि व्यापारः भवितुमर्हति, भवति च। अतः निर्विकल्पकं यत् प्रत्यक्षं तदपि प्रत्यक्षं, तदनन्तरं यत् ज्ञानं जायते सविकल्पकं तद् प्रत्यक्ष पदभावेव विद्यते इति नैयायिकाः। तथा च निर्विकल्पक सविकल्पकयोर्मध्ये किमन्तरम्? नैयायिकः एवं ब्रुवते यत् निर्विकल्पकं यत् ज्ञानं भवति तत् ज्ञानं वस्तुतः तस्य वस्तुनः ज्ञानं भवति यद् वस्तु अस्माकं पुरस्ताद् उपलब्धमस्ति, परन्तु तस्य ज्ञानस्य सत्यत्वं वा मिथ्यात्वं वा इति न निश्चेतुं शक्यम्। वस्तुतः तत् कदाचिदपि परिभाषया अपि अवगन्तुं न शक्यते। यतोहि तद्वस्तु यदस्ति तत् वस्तुनः ज्ञानमस्ति, तत्र परिचयः भवति, परन्तु सः परिचयः यः विद्यते सः कथं यथार्थः, कथम् अयथार्थो वा भवेत् इति न वक्तुं शक्यते। यतोहि यथार्थत्वं कस्य? यथार्थत्वं केवलं सविकल्पकस्य, निर्विकल्पकस्य न यथार्थत्वं, न यथार्थानुभवः। कुतः? अर्थः कीदृशः अस्ति? अर्थः संसारे विशिष्टः विद्यते, विशिष्ट एव अर्थः संसारे अस्ति। तथा च वैशेषिक सूत्रे द्रव्य गुणकर्मणाम् अर्थपदेन बोधः क्रियते, अर्थपदेन परिचयः दीयते। द्रव्य गुणकर्मणाम् अर्थपदेन परिचयो दीयते। कुत एतेषामेव अर्थत्वं? तत्र महत् प्रयोजनं विद्यते। अन्येषां न अर्थत्वं, तथा यथा एतेषां तत्र इदं कारणं विद्यते यत् एते विशिष्टाः भवन्ति। द्रव्यमपि विशिष्टं भवति, गुणोऽपि विशिष्टः भवति, कर्मापि विशिष्टं भवति। तर्हि विशिष्ट विषयकं यत् ज्ञानं भवति तत् ज्ञानं यथार्थं।
यतो हि संसारे विशिष्टस्य सत्ता विद्यते, विशिष्टस्य यत् ज्ञानम् अस्ति तत् ज्ञानं वस्तुतः यथार्थ ज्ञानं स्वीकर्तव्यं, स अनुभवः यथार्थः स्वीकर्तव्यः। यत्तु विशिष्टस्य ज्ञानं नास्ति, यत्र विशिष्टं नैव अनुभूयते तज्ज्ञानं यथार्थं नास्ति। यतो हि तज्ज्ञानं यथार्थं कुतो नास्ति? तज्ज्ञानस्य तस्य ज्ञानस्य यथार्थत्वाभावे युक्तिरियं यत् तस्य ज्ञानस्य यथार्थत्वाभावे युक्तिरियं भवति यत् वस्तु यथा विद्यते यदि तथा तस्य ज्ञानं नास्ति तर्हि कुतस्तस्य यथार्थता? यदि संसारे विशिष्टमेव विद्यते तर्हि विशिष्टं यदि ज्ञायते चेत् तदानीं विशिष्टस्य ज्ञानस्यैव यथार्थता भवितुमर्हति। यदि विशिष्टं संसारे नास्ति चेत् तर्हि विशिष्टस्य यदि ज्ञानं तर्हि विशिष्टज्ञानस्य अयथार्थता। तथा च नैयायिकाः एवं ब्रुवते यत् संसारे वस्तुतः विशिष्टा एव पदार्थाः सन्ति, तत्र केवलं विशेषणं भिन्नतया धृत्वा यदि तस्य ज्ञानं भवति तर्हि तज्ज्ञानं वस्तुतः विशिष्टज्ञानं न भवति, तज्ज्ञानं वस्तुतः केवलं परिचयात्मकं ज्ञानं भवितुमर्हति। अतएव परिचयात्मकस्य तस्य ज्ञानस्य यथार्थत्वं न स्वीकर्तुं शक्यं। यथार्थं ज्ञानं तु विशिष्टमेव, तस्यैव अतएव तस्यैव यथार्थानुभवत्वं स्वीक्रियते। निर्विकल्पकस्य अतएव यथार्थानुभवत्वं न स्वीक्रियते। अस्मादेव हेतोः तत्त्वचिन्तामणौ गङ्गेशोपाध्यायः सुस्पष्टतया ब्रवीति यत् निर्विकल्पकं तु प्रमा अप्रमा बहिर्भूतं व्यवहारानङ्गत्वात्। यतो हि निर्विकल्पकं यद् भवति तद् निर्विकल्पकं सर्वथापि प्रमा अप्रमा बहिर्भूतं। तत् प्रमा इत्यपि न वक्तुं शक्यते। कुतः? यतो हि तत् निर्विकल्पकं प्रत्यक्षं यथार्थानुभवरूपं नास्ति। कुतः यथार्थानुभवरूपं नास्ति? यतो हि तत्र यथार्थस्य वस्तु यथा विद्यते अर्थात अर्थः यथा अस्ति तथा ज्ञानं नास्ति। अयथार्थानुभवरूपमपि तद् वक्तुं न शक्यते। यतो हि अयथार्थत्वं यथार्थत्वं अयथार्थत्वं यथा परिष्क्रियते तदुभयमपि तत्र संगतं नास्ति, संगतं न भवति। यतो हि तदवति तत्प्रकारकोऽनुभवः यथार्थः, तदभाववति तत्प्रकारकोऽनुभवो अयथार्थः। तर्हि निर्विकल्पक प्रत्यक्षं तु तत्प्रकारकमेव न भवति। यतो हि निर्विकल्पके किमपि प्रकारतया न भासते। प्रकारतया कस्यचिदपि तत्र भानाभावात् तज्ज्ञानं तत्प्रकारकं न भवति। कुत्र तत्र प्रश्नः? इदं तत्प्रकारकं तदवति तत्प्रकारकं ज्ञानं किं वा तदभाववति तत्प्रकारकं ज्ञानं? यदि तत्प्रकारकमेव नास्ति तर्हि यदि कस्यचन पुत्र एव नास्ति, पुत्री वा सन्ततिरेव नास्ति, तर्हि सा सन्ततिः कति वर्षदेशीया इति प्रश्नस्य अवसर एव नास्ति। अपि तदवति तत्प्रकारक अनुभवत्वमपि तस्य न भवितुमर्हति, तदभाववति तत्प्रकारक अनुभवत्वमपि तस्य न भवितुमर्हति। द्वयमपि तत्र न प्रवर्तते। अतएव एतद् ब्रुवते नैयायिकाः यत् निर्विकल्पकं तु व्यवहारानङ्गमस्ति। व्यवहारः केन भवति? तत्रापि एतदपि अवगन्तव्यं। व्यवहारानङ्गत्वं कुतः? यतो हि व्यवहारः केन भवति? व्यवहारस्तु विशिष्टेनैव अर्थेन भवति। विशिष्टः यः अर्थः तेनैव कश्चन व्यवहारः भवति। यथा सामान्यमस्ति तर्हि सामान्येन व्यवहारो न जायते, सामान्य विशिष्टेन व्यवहारः जायते। सामान्य विशिष्टा या व्यक्तिः तया व्यक्त्या व्यवहारः जायते। अतएव व्यवहारः यदा भवति तदा व्यवहारः सः अर्थे न भवति। तर्हि व्यवहारानङ्गत्वात्
अतएव एतदुच्यते यत् निर्विकल्पकं यद् भवति ज्ञानं तद् व्यवहारागम नास्ति, व्यवहारानंगत्वात् तस्य प्रत्यक्षत्वं यद्यपि स्वीक्रियते परन्तु तस्य प्रत्यक्ष प्रमात्वं न स्वीक्रियते। प्रमात्वं प्रमालक्षणं तत्र न गच्छति, प्रमालक्षणस्य समन्वयः तत्र न भवितुमर्हति। तर्हि निर्विकल्पकत्वं नाम निष्प्रकारकत्वं, सविकल्पकत्वं नाम सप्रकारकत्वं। तथा च यज्ञान प्रकार युक्तमस्ति, अर्थात यस्मिन् ज्ञाने किमपि प्रकारतया भासते, विशेषणतया भासते, तज्ज्ञानं सप्रकारकं भवति, सविकल्पकं भवति। यस्मिन् ज्ञाने तु किमपि प्रकारतया न भासते, विशेषणतया न भासते, अतएव प्रकारतया न भासते, विशेषणतया न भासते, तज्ज्ञानं वस्तुतः निर्विकल्पकं भवति, निष्प्रकारकं भवति। तत्रापि एतद् यदन्तरं यथा वाचस्पतिश्रेण अव्यपदेश्य पदस्य व्यवसायात्मक पदस्य च निर्विकल्पक सविकल्पक रूपत्वेन अर्थः परिष्कृतः, तत्र इदमपि ध्येयं यत् अव्यपदेश्यं व्यवसायात्मकम् एतयोः पदयोः कश्चन विरोधः नैव प्रतिभाति। तथा किमपि ज्ञानम् अव्यपदेश्यमस्ति, अव्यपदेश्यं सत् कथं ज्ञानं व्यवसायात्मकं न भवितुमर्हति इति स्पष्टतः न प्रतिभाति। व्यवसायात्मकं सत् किमपि ज्ञानम् अव्यपदेश्यं कुतो न भवितुमर्हति एतदपि तत्र न प्रतिभाति, विरोधः पुरस्तात् नैव समायाति। परन्तु निर्विकल्पक सविकल्पकयोर्मध्ये तु सुस्पष्टं विरोधः। एकं ज्ञानं निर्विकल्पकम्, अपरं ज्ञानं सविकल्पकम्। तर्हि यस् ज्ञानं निर्विकल्पकम् अस्ति तज्ज्ञानं निष्प्रकारकं, यस् ज्ञानं सविकल्पकं तत् सप्रकारकम्। तत्र उच्यते वस्तुतः यदपि ज्ञानं जायते, मया ज्ञानस्य स्वरूप विषये एव एषः विचारः प्रतिपादितः आसीत्, अत्यन्तं संक्षेपेण स विचारः इदानीमपि उच्यते, तदनन्तरम् अग्रे चलिष्यामि। तत्र निर्विकल्पकं यस् ज्ञानमस्ति तत्र त्रयः विषयाः भासन्ते। एकः विषयः प्रकारतया भासते, अपरः विषयः संसर्गतया भासते, तृतीयः विषयः विशेष्यतया भासते। सविकल्पके एषा स्थितिः। निर्विकल्पके तु किमपि तत्र न प्रकारतया भासते, न वा किमपि संसर्गतया भासते, न वा किमपि विशेष्यतया भासते। यतोहि एतेषां त्रयाणां परस्परम् अत्यन्तं सम्बन्धः। यदि किञ्चित् प्रकारतया भासते तर्हि कस्यचन अन्यस्य विशेष्यतया भानम् अत्यन्तम् आवश्यकम्, अन्यथा तस्य प्रकारतया भानमेव न भवेत्। भानार्थम् एतद् आवश्यकं भवति यत् कस्यचन अन्यस्य विशेष्यतया भानमत्। तथा च एवम् उच्यते यस् ज्ञानं भवति टित्थोऽयं, गौरयं, शुक्लोऽयं, कमण्डलवानयम् इत्यादिकं सर्वमपि ज्ञानं सविकल्पकं भवति। तर्हि एतेषु ज्ञानेषु विशेष्य विशेषण भावेन ज्ञान भवति, किमपि विशेषणं भवति, किमपि अन्यत् विशेष्यं भवति। तथा च विशेषण ज्ञानं विशेषण ज्ञानमपि तत्र भवति, विशेष्य ज्ञानमपि तत्र भवति। किञ्चित् विशेषणतया भासते, किञ्चित् अन्यत्तु विशेष्यतया भासते। अत एव एतेषां ज्ञानानाम् एतस्य ज्ञानस्य इदमपि तत्र अवगन्तव्यं। तत्र बौद्धाः यथा वदन्ति, ते वदन्ति यत् अर्थ सामर्थ्य लब्ध जन्म यद् भवति तदेव स्वीकर्तुं शक्यं। यत् तावत् अर्थ सामर्थ्य लब्ध जन्म न भवति तस्य ज्ञानस्य प्रमात्वं नैव स्वीकर्तुं शक्यम्। तर्हि अनया रीत्यापि यदि पश्यामः तदानीमपि नैयायिकानां यः पक्षः सा सर्वथा उपयुक्ततया प्रतीयते, भासते
यतो हि अर्थः वस्तुतः विशिष्टः अस्ति, तर्हि विशिष्टस्य यद् ज्ञानमस्ति तद्ज्ञानमपि वस्तुतः अर्थसामर्थ्यलब्ध जन्म भवति। यतो हि तस्य ज्ञानमपि अर्थसामर्थ्यादेव जायते। अतः एव सविकल्पकस्यापि प्रत्यक्षत्वं निर्वहति। परन्तु तत्र इमं मनसि निधाय यत् निर्विकल्पकं यत् ज्ञानं भवति, सविकल्पकं च यत् ज्ञानं भवति, उभयविधमपि ज्ञानम् इन्द्रियार्थसन्निकर्षोत्पन्नं भवति इति धिया प्रत्यक्षलक्षणसूत्रे न्यायसूत्रकारेण एतद्द्वयमपि सङ्गृहीतं भवति। अन्यथा तु प्रमायाः यदा लक्षणं करणीयं तदा निर्विकल्पकस्य सङ्ग्रहः अपेक्षितः नास्ति। यतो हि निर्विकल्पकं यद् ज्ञानं भवति तत् प्रत्यक्ष प्रमाण न भवति। तर्हि प्रत्यक्ष प्रमाण भवति, तर्हि तदर्थं किं करणीयं, तत्र यथार्थानुभव इत्यपि लक्षणे योजनीयम्। यथार्थानुभव इति यदा लक्षणे योज्यते तदा काचिदपि समस्या न भवति। यतो हि यथार्थानुभवत्वेषति इन्द्रियार्थसन्निकर्षजन्यं यद् ज्ञानं तज्ज्ञानं प्रत्यक्षम् इति यदा उच्यते तदा निर्विकल्पके अस्य लक्षणस्य अतिव्याप्तिर्न जायते। तथा अनया रीत्या अस्य लक्षणस्य परिष्कारः, लक्षणस्य स्वरूपं वक्तुं शक्यम्। पुनश्च तदा ईश्वर प्रत्यक्षे अव्याप्तिवारणाय ईश्वर प्रत्यक्षं यद् भवति तद् ईश्वर प्रत्यक्षं वस्तुतः यद्भवति तत् इन्द्रियार्थसन्निकर्षोत्पन्नं न भवति, इन्द्रियेण तस्य अजायमानत्वात्। इन्द्रियात् तत् ज्ञानं न जायते। यतो हि ईश्वरस्य यद् ज्ञानमस्ति तज्ज्ञानं सर्वथा अजन्यं भवति, नित्यं भवति। अत एव ईश्वरीय ज्ञाने लक्षणस्य अव्याप्ति स्यात् इति धिया तत्र परिष्कारार्थं कृतं ज्ञानाकरणकं ज्ञानं प्रत्यक्षमिति। ज्ञानं यज्ञानं प्रति करणं न भवति तर्हि तज्ज्ञानं प्रति तु किमपि करणं नास्ति, कारणमेव नास्ति, कारणस्य का कथा, तर्हि तज्ज्ञानमपि अनेन सङ्गृहीतं भवति। अथवा अन्यः कल्पोऽपि गङ्गेशोपाध्यायेन आविष्कृतः। गङ्गेशः वदति यत् ईश्वर प्रत्यक्षं तु न लक्ष्यम्, ईश्वर प्रत्यक्षस्य तु तत्र लक्ष्यता एव नास्ति, अत एव इन्द्रियजन्यं ज्ञानं प्रत्यक्षम् इति रीत्या प्रत्यक्षलक्षणं वक्तुं शक्यम्। तथा च अनया रीत्या प्रत्यक्षस्य स्वरूपं वक्तुं शक्यम्। तथा च निर्विकल्पक सविकल्पक रूपेण प्रत्यक्षस्य स्वरूपं निर्वक्तुं शक्यम्। तत्र इदमपि अवगन्तुम् आवश्यकं भवति यत् निर्विकल्पकस्य स्वीकारे एव किमर्थम्, का आवश्यकता निर्विकल्पक स्वीकृतेः। यतो हि यदि अस्माकं तत्र मया पूर्वमपि प्रतिपादितम् आसीत् यत् सविकल्पकं यत् भवति तदेव अस्माकम् अनुभवे समायाति। निर्विकल्पकं यद् भवति तन् निर्विकल्पकम् अस्माकम् अनुभवे न समायाति कदाचिदपि। तर्हि निर्विकल्पकं यदि अस्माकम् अनुभवे एव न समायाति तर्हि निर्विकल्पकस्य कुतस्तावत् प्रत्यक्षत्वं स्वीकर्तव्यम् इति प्रश्नः तत्र समुदेति। तत्र नैयायिकाः एवं ब्रुवते यद् वस्तुतः तत्र साक्षात् प्रमाणमस्ति परन्तु तत्र अनुमानमस्ति। अनुमानेन, यतो हि नैयायिकानां नये ज्ञानं सर्वथा वेद्यमेव भवति इति न, कदाचित् बहुधा ज्ञानम् अवेद्यमेव भवति। ज्ञानेन केवलं वस्तुस्वरूप प्रकाशनं क्रियते, वस्तु प्रकाशितं भवति। तर्हि वस्तु प्रकाशितं जातं चेत् तर्हि ज्ञानेन यत् करणीयमासीत् तत् कृतं। तत्र ज्ञानेन यत् करणीयं तत् कृतं, तदनन्तरं काचिदपि तत्र समस्या नास्ति। यतो हि ज्ञानस्य कारणमस्ति, ज्ञानस्य प्रयोजनमस्ति विषयप्रकाशः। तर्हि विषयः प्रकाशितश्चेत् तर्हि तेन ज्ञानस्य यत् कृत्यमस्ति, प्रत्यक्षस्य यत् कृत्यमस्ति तत् कृत्यं प्रतिपादितम्। पुनः तदनन्तरं विषयः यदा
प्रकाशितः तत्र ज्ञानमपि प्रकाशितं न वा इति कश्चन प्रश्नः नास्ति, काचन आवश्यकता नास्ति। ज्ञानं कदाचित् अनुभवे समायाति, कदाचित् तु न समायाति। तर्हि निर्विकल्पकं तु एतादृशं ज्ञानं यत् नियमेन अतीन्द्रियम्। तर्हि सर्वमपि ज्ञानम् इन्द्रियगोचरमेव भवति इति न। अयमपि कश्चन विशेषः निर्विकल्पकस्य। यतोहि अन्यत्र ज्ञानेषु इन्द्रियगोचरता भवति, परन्तु इन्द्रियविषयता भवति। परन्तु निर्विकल्पकं यत् ज्ञानमस्ति तस्मिन् ज्ञाने इन्द्रियगोचरता एव नास्ति, इन्द्रियविषययोग्यता एव नास्ति। कुतः इन्द्रियविषययोग्यता अस्ति? तदपि एतदपि अवगन्तव्यं वस्तुतः। अत्रापि न्याय मतं यदस्ति तद् अवगन्तव्यं यत् प्रकार विशेष्य भावापन्नं यत् ज्ञानं तदेव ज्ञानं प्रत्यक्षीकर्तुं शक्यते। यत्तु प्रकार विशेष्य भावापन्नं न भवति तद्ज्ञानं कदाचिदपि प्रत्यक्षीकर्तुं न शक्यम्। अतएव निर्विकल्पकं ज्ञानम् अस्ति तज्ज्ञानं कदाचिदपि प्रत्यक्षीकर्तुं न शक्यते। सविकल्पकं तु प्रत्यक्षीकर्तुं शक्यं। तत्र कारणमिदं यत् तत्र प्रकार विशेष्य भावापन्नं भवति तज्ज्ञानम्। अतएव इति धिया एतदेव मनसि निहाय इदं तत्र प्रतिपाद्यते यत् निर्विकल्पं यज्ञानमस्ति तज्ज्ञानं यदि कदाचिदपि अनुभव मार्गे एव नावतरति तस्य स्वीकृतिरेव कुतः, का आवश्यकता तस्य स्वीकारः। अस्मिन् विषये बहुधा विचारः प्रचलति। प्राचीनैरपि केचन विचाराः कृताः, नवीनैरपि दार्शनिकैः अस्मिन् विचारः क्रियते यत् निर्विकल्पकस्य परित्यागः कुतो न कर्तुं शक्यः। तत्र एवं तु मे प्रतिभाति यत् निर्विकल्पकस्य स्वीकृतिः आवश्यकी भवति। यतोहि यदि निर्विकल्पकं न स्यात् तर्हि विकल्पकं न भवितुमर्हति इति कारणम्। कुतः सविकल्पकं न भवितुमर्हति? कुतः साक्षात् सविकल्पकं प्रत्यक्षम् उत्पादयितुं शक्यम्? अस्तु नाम उत्पादयितुं शक्यम्। एवं व्याख्यातुं शक्यते यदि अर्थः विशिष्टः अस्ति तर्हि विशिष्टस्य अर्थस्य साक्षादेव इन्द्रियद्वारा ज्ञानं भवितुमर्हति। तर्हि विशिष्टस्य अर्थस्य ज्ञानं साक्षादेव भवितुमर्हति। तर्हि कः का आवश्यकता विद्यते निर्विकल्पकस्वीकारस्य। गङ्गेशोपाध्यायैः अन्यैरपि नव्यनैयायिकैः तत्र एकः मार्गः आविष्कृतः। मार्गः एषः विद्यते यद् विशिष्टज्ञानं भवति निर्विकल्पकप्रत्यक्षं सर्वापि विशिष्टबुद्धिः विशेषण विशेष्य विषया। विशिष्टबुद्धित्वात् दण्डीपुरुषितिशबुद्धिवत् यथा दण्डीपुरुषः इति विशिष्टबुद्धिर्विद्यते सा विशिष्टबुद्धिः दण्डज्ञानं विना न भवितुमर्हति। यदि दण्डो नैव ज्ञायते चेत् तर्हि दण्डीपुरुषः इति विशिष्टबुद्धिर्न भवितुमर्हति। अतएव दण्डीपुरुषः इति विशिष्टबुद्धिं प्रति दण्डज्ञानं कारणं भवति। सत्यं यदि दण्डीपुरुषः इति विशिष्टबुद्धिं प्रति दण्डज्ञानं कारणं भवति तर्हि दण्डज्ञानाभावे दण्डीपुरुषः इति विशिष्टबुद्धिर्न भवितुमर्हति। अतएव यदि कुत्रचित् स्थले अयं घटः इति ज्ञानं भवति तर्हि दण्डीपुरुषः इति ज्ञानम् अयं घटः इति ज्ञानम् एते द्वे ज्ञाने सर्वथापि समाने भवतः। कथं समाने भवतः? दण्डीपुरुषः इति यद् ज्ञानं भवति घटः दण्डीपुरुषः विशेष्यभूतः दण्डस्तु विशेषणभूतः। द्वयोः कश्चन संयोगात्मकः सम्बन्धः अपि विद्यते। तर्हि यदि प्रथमं दण्डज्ञानं नास्ति, यदि कश्चन जन भवान् दण्डेन परिचितः नास्ति तदा
दण्डी पुरुषः इति ज्ञानं न भवितुमर्हति। तर्हि दण्डपरिचयः प्रथमम् अपेक्षितः, दण्डस्य ज्ञानं प्रथमम् अपेक्षितम्। तस्य ज्ञानं यदि प्रथमम् अपेक्षितं तर्हि तदानीमेव अनन्तरं दण्डी पुरुषः इति ज्ञानं भवितुमर्हति। यदि दण्डस्य परिचयः प्रथमं नास्ति चेत् तर्हि दण्डी पुरुषः इति ज्ञानं न भवितुमर्हति। तर्हि अनया रीत्या नैयायिकाः एवं ब्रुवते, प्रथमं दण्डज्ञानम् अपेक्षितं। तत्र एवं समाधातुं शक्यं यत् भवान् नैयायिकः सर्वथा इन्द्रियजन्यमेव विशेषणज्ञानं भवति इति न स्वीकरोति। कदाचित् स्मरणात्मकमपि विशेषणज्ञानं भवति भवतां मते। तथा ही कुत्र भवति विषय, तत्र विषय ज्ञानं भवति। यथा उदाहरणमस्ति, देवदत्ता इति प्रत्यभिज्ञा यत्र जायते, तर्हि सोऽयं प्रत्यभिज्ञा इति यज्ज्ञानमस्ति तर्हि तत्तांशः अत्र प्रत्यक्षतः नैव ज्ञायते, किन्तु तत्तांशः अत्र स्मरणद्वारा समायाति। स्मरणद्वारा यथा तत्तांशः सोऽयं देवदत्तः इत्यत्र समायाति, तर्हि सोऽयं देवदत्तः इति ज्ञानमपि न्यायनये प्रमात्मकमस्ति। तथैव दण्डी पुरुषः इति ज्ञानमपि अस्ति, तथैव अयं घटः इति ज्ञानमपि अस्ति। तर्हि अयं घटः इति ज्ञानमस्ति, दण्डी पुरुषः इति ज्ञानमस्ति। यत् ज्ञानमस्ति स्वयं देवदत्तः इति एतत्त्रयं ज्ञानं समकोटिकं समानमस्ति सर्वथा, सविकल्पक प्रत्यक्ष रूपं। परन्तु सोऽयं देवदत्तः इत्यत्र विशेषण ज्ञानं चक्षुषा न जन्यते, सर्वथापि चक्षुषा न जन्यते। कथं जन्यते? तत्र स्मरणद्वारा समायाति, ज्ञानलक्षण सन्निकर्षद्वारा समायाति। तर्हि ज्ञानलक्षण सन्निकर्षद्वारा तत्तांशः समायाति। तर्हि तत्तांशः यदा ज्ञानलक्षण सन्निकर्षद्वारा यथा तत्र समायाति, तथैव अन्यत्रापि अन्यत्र स्थले सर्वत्रापि कुतो न सन्निकर्षद्वारा स्मरणद्वारा एव विशेषण ज्ञानं भवेत्। तर्हि अयं घटः इदानीं यत् यज्ञानं भवति तत्र अयं घटः इति ज्ञानं प्रति ज्ञानं कारणं भवति। तर्हि घटत्वज्ञानं स्मरणात्मकम् अत्र भवितुमर्हति, यतो हि पूर्वं घटत्वज्ञानं सञ्जातमासीत्। घटत्वज्ञानं सञ्जातमासीत्, अतः एव तत्र घटस्य स्मरणम् इदानीं भविष्यति, स्मरणद्वारा घटज्ञानम् अत्र भविष्यति इति कश्चन पक्षः भवितुमर्हति। गङ्गेशः एवं भवति वदति यत् अनया रीत्या पूर्व ज्ञानरीत्या परजन्मनः पूर्वजन्मनः सिद्धिस्तु भवितुमर्हति, परन्तु सर्वथापि अनया रीत्या एतद्व्याख्यानं नास्ति। पूर्व एषा तस्य व्याख्यानार्थं भवान् पुनर्जन्मनः सत्तामपि अत्र आनति मध्ये। अतएव व्याख्या अत्यन्तं गुरुतरा व्याख्या भवति, गौरवः भवति। तर्हि एतद् नैव स्वीकर्तव्यम्। तदपेक्षया एतत् स्वीकारं सर्वथापि स्मरात्मकमेव विशेषज्ञं जायते, विषयज्ञानम् सन्निकर्षादेव जायते। अतएव एक लघुभूतात्मना। तर्हि अनया रीत्या विशेषणज्ञानं निर्विकल्पेण जन्यते। अतएव निर्विकल्पके यदा तदनन्तरं सकल्पज्ञानं भवितुमर्हति। विशेषणज्ञानस्य प्रथमं सञ्जातत्वात् विशेषणज्ञानं प्रथमं सञ्जातम्, अतः एव तदनन्तरं विशिष्टबुद्धिर्भवितुमर्हति। तत्र विशिष्टबुद्ध्यौ जायमानायां काचिदपि समस्या तत्र नास्ति।
अतएव निर्विकल्पकस्य सिद्धिर्भविष्यति इति गंगेशोपाध्यायस्य सिद्धान्तः। तत्र इदं प्रष्टुं शक्यं यत् भवान् यथा वदति बुद्धिं प्रति विशेषण ज्ञानं कारणं भवति, कुतः एतदेव स्वीकर्तव्यम्? कुतः एतदेव न स्वीक्रियते यत् विशिष्ट बुद्धिः साक्षादेव कुतो न भवितुमर्हति? विशिष्ट बुद्धिः साक्षादेव कुतो न भवितुमर्हति इति प्रष्टुं शक्यते। तथा हि विशिष्ट बुद्धिः विशेषण ज्ञानजन्याय भवेत् इति कुतः आवश्यकम्? कदाचित् अया इत्यापि विशिष्ट बुद्धिः भवितुमर्हति यत् तत्र विशेषणं तत्रापि विशेषणान्तरम् इति रीत्या काचित् विशिष्ट बुद्धिर्भवितुमर्हति। अर्थात् एकं ज्ञानसञ्जातं तत्र विशेषं तत्र विशेषणेऽपि किमपि विशेषान्तरम् इति रीत्या ज्ञानं भविष्यति। तेव ज्ञाने अनेव रीत्या विशिष्ट बुद्धिर्भवितुमर्हति। तर्हि तत्र का समस्या? तत्रापि काचित् समस्या नास्ति। कुतः ज्ञानं विशेषणजन्यं भवति इति कुतः स्वीक्रियते? अर्थात् कारणमिदं यद् भवतु नाम अन्यत्र स्थले शाब्दबोधस्थले वा भवेत्, अनुमानस्थले वा भवेत्, विशिष्ट बुद्धिः विशेषणज्ञानजना भवति। परन्तु प्रत्यक्षस्थलेऽपि विशिष्ट बुद्धिः प्रत्यक्षक्रमेण जायमाना विशिष्ट बुद्धिः कुतः विशेषणज्ञानजन्या एव भवेत् इति निर्धारितं तत्र। अर्थात् तत्र अस्तीव निर्धारकम् किम्? अर्थात् प्रथमं विशेषणज्ञानं भविष्यति, तदनन्तरं भविष्यति इति क्रम एव कुतः स्वीकार्यः? यदि एषा क्रमः स्वीक्रियते तर्हि का क्षतिः? एषः क्रमः स्वीक्रियते तर्हि का क्षतिः इति एकः प्रश्नः महत्वपूर्णः पुरस्तात् समायाति। तत्र एषः प्रश्नः उपस्थापितः अरिन्दम चक्रवर्ती महोदयैः स्वकीय आलेखे। तत्र एतत् प्रतिभाति यत् यदि विशेषज्ञान विशिष्ट बुद्धेः क्रमः स्वीक्रियते, अर्थात् प्रथमं विशेषणज्ञानं तदनन्तरं विशिष्ट बुद्धिः इति क्रमः यदि स्वीक्रियते तर्हि कदाचिदपि भ्रमात्मकं ज्ञानं नैव व्याख्यातुं शक्यते। सर्वत्रापि प्रमात्मम् एव ज्ञानं विद्यते। कुतः प्रमात्मकं ज्ञानं भविष्यति? यतोहि अयं घटः इति ज्ञानं यः जायते, किं वा रजते रजतम् इति यत् ज्ञानं जायते, किं वा शुक्तौ इदं रजतम् इति यत् ज्ञानं जायते, इति ज्ञानस्य भिन्नः क्रमः कथम्? यतोहि इदं रजम् इति ज्ञानं भवति, तत्र इदमांशस्तु प्रत्यक्षता एव ज्ञायते। तत्र एतत्तु मीमांसैरपि प्राभावैरपि स्वीक्रियते। तर्हि इदमंशः प्रत्यक्षतः एव ज्ञायते। अंशः रजतत्वं प्रत्यक्षतः न ज्ञायते, स्मरणात्मकम् इति प्रकारः। नैयायिका किं वदति? इदं रजतम् इति ज्ञानम् अस्ति, तज्ज्ञानं शुक्तौ रजतं यद् ज्ञानं तज्ज्ञानं यद्यपि भ्रमात्मकमस्ति तथापि तज्ज्ञानं विशेषेण सह इन्द्रियसन्निकरात् लौकिकेन्द्रियसन्निकर्षात् विशेषणेन सह अलौकिकेन्द्रियसन्निकर्षात्, अर्थात् विशेषणेन सह ज्ञानसन्निकर्षवशात् ज्ञानं जायते। यत्र तु रजते इदं ज्ञानं भवति तर्हि रजते लौकिकसन्निकर्ष तत्त्वेऽपि लौकिकसन्निकर्षः, तर्हि रजतत्वविशिष्ट रजतविषयकं ज्ञानं तत्र जायते। तथा च अनैत्या या विद्यते तथा नैयायिकाः स्वीकुर्वन्ति तया रीत्या यच्चात्मः, तर्हि निर्विकल्पकात्मकं ज्ञानं, तदनन्तरं स्मरणं भवति, स्मरणादनन्तरम् इदं रजतम् इति ज्ञानं भवितुमर्हति। निर्विकल्पकानन्तरं शुक्तिर्विकल्पकानन्तरं रजत
स्मरणं भवितुमर्हति, रजतत्वस्य स्मरणात् रजतत्वप्रकारकं ज्ञानं भविष्यति, कदाचित् तु रजतत्वविषयकं ज्ञानं भवितुमर्हति। एतद् उभयथापि भवितुमर्हति। यदि सर्वथापि एतदेव स्वीक्रियते यत् प्रत्यक्षतः एव विशिष्टं ज्ञानं तत्र जायते, तर्हि भ्रमः कुतः भवेत्? भ्रमस्य कारणं तत्र न भवितुमर्हति। यतोहि विशिष्टं तु एकमेव तत्र, विशिष्टः यः अर्थः तु एकः एव, परन्तु विशिष्टस्य अर्थस्य तत्र यद् ज्ञानं सञ्जातं तत्तु एकदैव ज्ञानं सञ्जातं। प्रथमं किमपि निर्विकल्पकात्मकं ज्ञानं नास्ति, पुनश्च निर्विकल्पकात्मकं ज्ञानं नास्ति, तर्हि किं स्यात् उद्बोधकम्? वस्तुतः निर्विकल्पकं यज्ञानं भवति तज्ज्ञानम् उद्बोधकं भवति। निर्विकल्पज्ञानेन उद्बोधनद्वारा स्मरणं जायते। भवान् तु निर्विकल्पकमेव साक्षात् न स्वीकरोति, सविकल्पकमेव साक्षात् स्वीकरोति। सति चैवं यदि निर्विकल्पकं न जायते चेत् तर्हि स्मरणं कुतः भविष्यति? स्मरणाभावे भ्रमः कथं भविष्यति? पुनश्च एषैव परिस्थितिः, एष समस्या सोऽयं देवदत्तः भवितुमर्हति। हि ज्ञानं विद्यते, तज्ज्ञानं सोऽयं इति ज्ञानं विद्यते, तज्ज्ञानम् अपि तत्तांशः कथं ज्ञायते? यतोहि प्रथमं तु भवान् निर्विकल्पकं न स्वीकरोति। यदि निर्विकल्पकं न भवति चेत् तर्हि कथं तत्र तत्तांशः स्मरणद्वारा कथं समायाति? अतः एव तत्र एतत् स्वीकर्तव्यं सोऽयं देवदत्तः इत्यतः अपि इदन्तांशः अयं देवदत्तः, देवदत्तत्वं पुनश्च देवदत्तः, तद्वयोः सम्बन्धः, एकत्र एतत् त्रिविषयकं निर्विकल्पकं प्रथमं जन्यते, तदनन्तरं स्मरणद्वारा तत्तांशः समायाति, तत्तांशस्यापि समागतत्वात् तदनन्तरं सविकल्पक प्रत्यक्षं भवति सोऽयं देवदत्तः। तथैव तु इदं रजतम् इति भ्रान्तिः यदा भवति तदानीमपि इदमंशः प्रत्यक्षतः समायाति, रजतत्वांशः स्मरणद्वारा समायाति। दोषवशात् निर्विकल्पके येषाम् अर्थानां ज्ञानं सञ्जातं तेषामेव अर्थानां तत्र भानं भविष्यति इति नास्ति। तो हि तत्र तु परिचय एव सञ्जातः विषयस्य। तर्हि परिचय एव यथा विषयस्य सञ्जातः निर्विकल्पके, तदनन्तरं स्मरणद्वारा भ्रान्तिरपि भवितुमर्हति, सविकल्पिका भ्रान्तिः भवितुमर्हति। अतः एव एतद् उभयमपि न्यायदृष्ट्या यदा स्वीक्रियते तदा सम्यक्तया व्याख्यातुं शक्यम्। अतः एव निर्विकल्पकमपि प्रत्यक्षं स्वीकर्तव्यम् इति अस्माकम् अभिमतमस्ति। निर्विकल्पकं स्वीक्रियते चेत् तदा सविकल्पकस्य तत्र इदं वस्तुतः प्रश्नद्वयं भवति। एकः प्रश्नः भवति निर्विकल्पकः कथं स्वीक्रियते, अपरः प्रश्नः भवति सविकल्पकस्य प्रत्यक्षत्वं कुतः स्वीक्रियते। तत्र सविकल्पकस्य प्रत्यक्षत्वं कुतः स्वीकर्तव्यम्? अत्र कारणमिदमेव यत् विशेषणज्ञान, यद्यपि विशेषणज्ञानजन्यं भवति सविकल्पकं, तर्हि सविकल्पकं ज्ञानेन जन्यते। सविकल्पकं यद्यपि ज्ञानेन जन्यते, परन्तु ज्ञानजन्यत्वेपि तस्य सविकल्पकस्य प्रत्यक्षत्वं नैव खण्डयितुं शक्यं। तत्र कारणमिदं यत् प्रत्यक्षं तत् व्यवहाराङ्गं तदेव विद्यते। अर्थात् सविकल्पकादेव अस्माकं हानूपादेय व्यवहारस्य सञ्जातत्वात्। तत्र कारणं किम्? एवं पश्यतु, ज्ञानजन्य व्यवहारं प्रति सविकल्पकमेव कारणम्। अत्र किं प्रयोजनं? कथम् एतद् व्याख्यातव्यम्?
ज्ञानजन्या भवेदिच्छा इच्छाजन्या भवेत् कृतिः इति क्रमः। तर्हि ज्ञानजन्या भवेदिच्छा, यद विषयकं ज्ञानं संजातं तद विषयिणी इच्छा जायते इति सामान्यतया स्वीकर्तव्यम्। परन्तु पश्यतु, यद विषयकं ज्ञानं संजातं, प्रथमं कदाचित् पश्यतु आम्र विषयकं ज्ञानं संजातं, तदनन्तरम् आम्र विषयिणी इच्छा संजायते आम्र विषयक ज्ञानेन। तर्हि कदाचित् केनचित् आम्रफलं भोक्तमासीत्, आम्रं पश्यति, तर्हि आम्रं पश्यन् तस्य आम्र विषयिणी इच्छा, आम्रफल विषयिणी इच्छा संजायते। परन्तु यदि द्वयोः इदं निर्विकल्पकम् एव ज्ञानं प्रथमं संजातं, सविकल्पकं ज्ञानं न संजातं, तर्हि कथम् एषा इच्छा भवितुमर्हति? यतोहि प्रथमं यस्य ज्ञानं संजातम् आसीत् निर्विकल्पकं ज्ञानं, तस्य ज्ञानस्य यः विषयः स तु सर्वथा भिन्नः। एतस्मात् एतस्य ज्ञानस्य विषयात् पूर्वतन ज्ञानस्य विषयः सर्वथा भिन्नः। तर्हि द्वयोः सर्वथा भिन्नत्वात् इच्छैव न निर्वहति। अतएव एतत् स्वीकर्तव्यं यत् यत् प्रकारकं ज्ञानं तत्प्रकारिका इच्छा भवति। तर्हि यत् प्रकारकं ज्ञानं तत्प्रकारिका इच्छा भवति। आम्रत्व प्रकारकं ज्ञानं तर्हि आम्रत्व प्रकारिका इच्छा भवति। तर्हि निर्विकल्पकेन ज्ञानेन न निर्वाहः भवितुमर्हति। यतोहि निर्विकल्पकं तु ज्ञानं कदाचिदपि सप्रकारकं न भवति, तत्र किमपि विशेषणतया न ज्ञायते। एतत्तु बौद्धैरपि स्वीकर्तव्यं। यतोहि ते तु एवं वदन्ति यद् विशेषण विशेष्य भावः सर्वथापि काल्पनिकः भवति। तर्हि विशेषण विशेष्य भावः सर्वथापि काल्पनिकः, तर्हि निर्विकल्पकं यद् ज्ञानं तत्र विशेषण विशेष्य भावः तेषामपि नास्ति, न भवितुमर्हति। एवं वदन्ति यद् विशेषण विशेष्य भावः काल्पनिकः नास्ति, यतोहि अस्माकं सर्वोऽपि व्यवहारः तदाधारीकृत्यैव भवति। अतएव सविकल्पक प्रत्यक्षस्य प्रत्यक्षत्वं स्वीकर्तव्यम् इति प्रथमः कल्पः। अपरः कल्पः निर्विकल्पकस्यापि परित्यागः नैव कर्तुं शक्यते। तथा अतएव अनया रीत्या एवं समाहाररूपेण इदानीम् अवगन्तव्यं यत् प्राचीनन्याये यथा निर्विकल्पक सविकल्पक रूपेण प्रत्यक्षस्य द्वैविध्यं नैव स्वीकृतमासीत्, व्यवसायात्मक अभ्यपदेश्यं व्यवसायात्मकम् एकमेव प्रत्यक्षं ज्ञानं स्वीकृतमासीत्। नव्यनैयायिकैस्तु निर्विकल्पक सविकल्पक रूपेण प्रत्यक्षस्य विभागद्वयं प्रकारद्वयं स्वीकृतम्। एकं तावत् प्रमात्मकम्, अपरं तावत् प्रमा अप्रमा बहिर्भूतं स्वीक्रियते। तत्रापि निर्विकल्पकं यत् ज्ञानं भवति तस्य ज्ञानस्य या विषयता भवति सा विषयता तुरीया विषयता प्रोच्यते। तुरीया नाम प्रकारता, संसर्गता, विशेष्यता भिन्ना काचित् विशेष्यता। अर्थात् सा विषयता प्रकारता अस्ति इति न वक्तुं शक्यं, संसर्गता अस्ति इति न वक्तुं शक्यं, विशेष्यता अस्ति इति न वक्तुं शक्यं। तत्र इदं कारणं भवति, अर्थात् एते त्रयः तदानीमेव भवितुमर्हन्ति यदा एते त्रयः सन्ति, अर्थात् एकं विहाय अन्यौ द्वौ तत्र न स्थातुं प्रभवतः। अर्थात यदि प्रकारता नास्ति तर्हि विशेष्यता संसर्गते न भवितुमर्हतः, यदा संसर्गता नास्ति तर्हि प्रकारता विशेष्यते न भवितुमर्हतः। तैव रीत्या एकं विहाय एते त्रयः सहैव भवन्ति सर्वथापि। तर्हि तत्र सविकल्पके एते त्रयः भवन्ति, निर्विकल्पके तु एते त्रयः अपि न भवन्ति। न काचिदपि एतासु त्रिषु भवति निर्विकल्पके। तर्हि यत् निर्विकल्पकं ज्ञानं भवति तत् सर्वथा प्रकार संसर्ग शून्यं भवति। तत्र तज्ज्ञानं केवलं परिचयात्मकमेव विद्यते। अतएव प्रत्यक्षस्य एष एव क्रमः नवीनैस्तु अनया रीत्या परिष्कृतः यत् निर्विकल्पके तावत् वस्तुनः ये धर्माः सन्ति, यद् विशेष्यमस्ति
यः संसर्गः अस्ति स सर्वोऽपि घटकः परिचितो भवति। परिचयानन्तरं तेषां व्यवस्थितीकरणं भवति, अर्थात् सविकल्पके केवलं व्यवस्थितीकरणं। स्थितीकरणं किम्? इन्द्रियस्य व्यापारः किं वा मनसः व्यापारः? एषोऽपि प्रश्नः समायाति। तत्र नैयायिकः एवं ब्रुवते यत् किमपि तादृशं ज्ञानं न भवितुमर्हति यत्र मनसः व्यापारो न भवेत्, यतोहि मनस्तु सर्वमपि ज्ञानं प्रति कारणं भवति। अत एव एवम् उच्यते मनोजन्यत्वात् मानसं चेत् सर्वस्यैव ज्ञानस्य मानसत्व प्रसंगः। तर्हि न किमपि तादृशं ज्ञानं भवितुमर्हति यत् केवलम् इन्द्रियजन्यं भवेत्। अतएव सविकल्पकस्य मनोजन्यत्वात् इन्द्रियजन्यत्वं न निषेद्धुं शक्यम्। अर्थात् तज्ज्ञानं मनोजन्यमस्ति इति हेतोः नैतद् वक्तुं शक्यं यत् तत् प्रत्यक्षं नास्ति। तर्हि मनोजन्यत्व इन्द्रियजन्यत्वयोर्वस्तुतः कश्चन विरोधः नास्ति। यत् इन्द्रियजन्यमपि ज्ञानं भवति तज्ज्ञानं मनोजन्यं भवितुमर्हति, तत्र काचित् समस्या नास्ति। अतएव एष एव क्रमः, एतदेव विवेचनं नव्यदृष्ट्या अनुमान प्रत्यक्षस्य भवति। यथा नवीनैः तत्र एतत् एवं व्याख्यानद्वयेन भवान् एवं अवगन्तुं शक्नोति यत् कया रीत्या प्रत्यक्षस्य स्वरूपं प्राचीन न्यायात् नव्य न्याये परिष्कृतं परिवर्तितं च भवति। तत्र बहवो विचाराः परित्यक्ताः भवन्ति, केचन च नवीनाः विचाराः तत्र योजिताः भवन्ति। तर्हि अनेन क्रमेण शोधदृष्टिः तत्र नेया अन्येषामपि विषयाणाम् अनयैव रीत्या विवेचनं करणीयं, तत्र चिन्तनीयं। यतोहि तत्र नैके विषयाः सन्ति यत्र नवीनैः नैयायिकैः परकालीनैः दार्शनिकैः बहुधा विचारः विहितः अस्ति। अत्रैव विरमामि।